श्रीगणपत्यथर्वशीर्षं हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यम्। ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यम्, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यम्। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सुरोम। गणादिं पूर्वमुच्चार्य वरणादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणरुद्धम् एतत्तव मनुस्वरूपम्। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्। नादः सन्धानम्, संहिता सन्धिः, सैषा गणेशविद्या गणकऋषिः। निच्छृद्गायत्री छन्दः, श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि, तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम्, अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजम्। रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं। भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये। नमस्ते स्तुलम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री एकाक्षरगणपतिकवचं गणेशो मे शिरः पातु, फालं पातु गजाननः। नेत्रे गणपतिः पातु, गजकर्णः श्रुति मम। कपोलौ गणनाथस्तु
घ्राणं गन्धर्वपूजितः। मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु कण्ठं पातु मदोत्कटः। स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपति रुदरं मे महोदरः। नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुहपूजितः। ऊरू मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः। चरणौ दुर्जयः पातुर्साङ्गं गणनायकः। आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः। प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः। नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः। प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धीशो ईशान्यामीशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवागोक्षीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडो सन्ध्ययोऽसुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः। सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां। धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः। धनं धान्यगृहान् दारान् पुत्रान् पौत्रान् सखींस्तथा। एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः। सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः। एककालं द्विकालं वा त्रिकालं वापि भक्तितः। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते। सर्वपापविनिर्मुक्तो जायते भुवि मानवः। यं यं कामयते मर्त्यः सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षाण्मासान्नात्र संशयः। मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं। स्मरणादेव जायन्ते नात्र कार्या विचारणा। सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं। सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं। धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं। न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित्। भूर्जे लिखित्वा विधिवद् धारयेद्यो नरः शुचिः। एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम्। एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं। यो धारयेन्महेशानि न विघ्नैरभिभूयते। गणेशहृदयं नाम कवचं सर्वसिद्धिदं। पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता। न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित्। दातव्यं भक्तियुक्ताय गुरुदेवपराय च। श्रीहरिद्रागणेशकवचं शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये। पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि।
ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गडाधिपः गडाक्रीडो नेत्रयुगं नासायां गडनायकः गडक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटीदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारूढः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घगणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्व आपत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किम् अन्यैरसदा आलापैः यत्र आयुर्व्यतामियात्। हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सुरोम गणादिं पूर्वमुच्चार्य वरणादिं तदनन्तरम्
अनुस्वारः परतरः अर्धेन्दुलसितं तारेडरुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राडं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुती मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययोऽसुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यगृहान् दारान् पुत्रान् पौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान्
सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षाण्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटीदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारूढः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घगणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्व आपत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किम् अन्यैरसदा आलापैः यत्र आयुर्व्यतामियात्। हरिः ॐ। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि।
त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सुरोम गणादिं पूर्वमुच्चार्य वरणादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेडरुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राडं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात्
अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सुरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वरश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः। सैषा गणेशविद्या गणकऋषिः नृचिद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुगं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटीदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारूढः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घगणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं
सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्व आपत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किम् अन्यैरसदा आलापैः यत्र आयुर्व्यतामियात्। हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सुरोम गणादिं पूर्वमुच्चार्य वरणादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणरुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं
जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुती मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययोऽसुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यगृहान् दारान् पुत्रान् पौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षाण्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवद् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन्महेशानि
न विघ्नैरभिभूयते। गणेशहृदयं नाम कवचं सर्वसिद्धिदं। पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता। न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित्। दातव्यं भक्तियुक्ताय गुरुदेवपराय च। शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये। पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि। सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुगं नासायां गणनायकः। गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटीदेशे एकदन्तो नितम्बके। लम्बोदरः सदा पातु गुह्यदेशे ममारूढः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घगणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं प्रपठे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं। सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं। सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं। सर्व आपत्तिप्रशमनं सर्वशत्रुक्षयङ्करं। ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः। पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं। समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले। किम् अन्यैरसदा आलापैः यत्र आयुर्व्यतामियात्। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात्। सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः।
त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सुरोम गणादिं पूर्वमुच्चार्य वरणादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणरुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुती मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्यामीशनन्दनः
ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययोऽसुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यगृहान् दारान् पुत्रान् पौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षाण्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटीदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारूढः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घगणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्व आपत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा
ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किम् अन्यैर्सदा आलापैः यत्र आयुर्व्यतामियात् इति श्रीविश्वसारतन्त्रे हरिद्रागणेशकवचं सम्पूर्णम्।